ॐ श्री महालक्ष्मै नमः। अथ श्री सूक्तम् ध्यानम्। ॐ या श्रीः स्वयं सृगतीनां भवनेष्वलक्ष्मी पापात्मनां कृतधेयां हृदयेषु बुद्धिः श्रद्धा सदां कुलजना प्रभवस्य लज्जा तां त्वां नतः स्म परिपालय देवि विश्वम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वम्बुरसानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वहवै शेर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपहवै श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोतविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियम् मनसः काममाकूतिं वाचः सत्तमसेमहे पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकले तव समे गृहे निच देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मी मनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वम्बुरसानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै शेर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पदमे स्थितां पद्मवर्णा तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोतविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं मनसः काममाकूतिं वाचः सत्तमसीमहे पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूतां वै सम्भव कर्द
कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिगले तव समेग्रहे निज देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै शेर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु वां देवसखः कीर्तिश्च वडिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे चुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियां मनसः काममाकूतिं वाचः सत्यमसीमहि पशो नाम रूपमन्नस्य मयि श्रीः सयदां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिगले तव समेग्रहे निज देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ इदं महालक्ष्मै नमः ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वहवै शेर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपहवै श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोतविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां
लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियम् मनसः काममाकूतिं वाचः सत्तमसेमहे पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकले तव समे गृहे निच देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मी मनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत विल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं मनसः काममाकूतिं वाचः सत्तमसीमहि पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूतां मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य तां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत विल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः
उपैतु वां देवसखः कीर्तिश्च वडिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे चुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपः वै श्रियां मनसः काममाकूतिं वाचः सत्यमसेमहे पशो नाम रूपमन्नस्य मयि श्रीः सयदाम्यसः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिगलितव समे ग्रहे निजदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यः करणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ इदं महालक्ष्मै नमः ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वहवै श्रीर्मार्देवी अजुस्तां कांसोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपः वै श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोतविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च वाहिया अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपः वै श्रियम् मनसः काममाकूतिं वाचः सत्यमसेमहे पशो नाम रूपमन्नस्य मयि श्रीः श्रेयदाम्यसः कर्दमेन प्रजाभूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिगलितव समे गृहे निचदेवी मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कांसोऽस्मितां हिरण्यप्राकारा
माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवरला तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां मृडे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्थो वृक्षोतविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुतु मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं मनसः काममाकूतिं वाचः सत्तमसीमहि पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूतां वै सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिगले तव समे गृहे निज देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै शेर्माद्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां मृडे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्थो वृक्षोतविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु वां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुतु मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिगले तव समे गृहे निज देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ इदं महालक्ष्मै नमः ॐ
हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वम्बुरसानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वहवै शेर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपहवै श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोतविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च वाहिया अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियम् मनसः काममाकूतिं वाचः सत्तमसेमहे पशूनामरूपमन्नस्य मयि श्रीः श्रेयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलित वस मे गृहे निच देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मी मनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वम्बुरसानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै शेर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पदमे स्थितां पद्मवर्णा तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तो वृक्षोतविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च वाहिया अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं मनसः काममाकूतिं वाचः सत्तमसीमहे पशूनामरूपमन्नस्य मयि श्रीः श्रेयतां यशः कर्दमेन प्रजा भूतां मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलित वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले
आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै शेर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोदविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु वां देवसखः कीर्तिश्च वडिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे चुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियां मनसः काममाकूतिं वाचः सत्यमसेमहे पशो नाम रूपमन्नस्य मयि श्रीः सयदां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिगले तव समे गृहे निज देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ इदं महालक्ष्मै नमः ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वहवै शेर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपहवै श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोतविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं
मनसः काममाकूतिं वाचः सत्तमसेमहे पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलित वसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मी मनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पद्मे स्थितां पद्मवरला तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे आदित्यवर्णे तपसोऽति जातो वनस्पतिस्थो वृक्षोत विल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं मनसः काममाकूतिं वाचः सत्तमसीमहे पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूतां वै सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलित वसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य तां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत विल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः
उपैतु वां देवसखः कीर्तिश्च वडिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे चुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपः वै श्रियां मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्नस्य मयि श्रीः संयदाम्यसः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिगले तव समे गृहे निज देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ इदं महालक्ष्मै नमः ॐ हिरण्यवर्णां हरिणीं सुवर्णजितस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वहवै शेर्मार्देवी अजुस्तां कांसोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपः वै श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोत विल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च वाहिया अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपः वै श्रियम् मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्नस्य मयि श्रीः श्रयदाम्यसः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिगले तव समे गृहे निच देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै शेर्मार्देवी अजुस्तां कांसोऽस्मितां हिरण्यप्राकारा
माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवरला तामिहोपः वै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां मृडे आदित्यवर्णे तपसोऽति जातो वनस्पतिस्थो वृक्षोत विल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुतु मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपः वै श्रियं मनसः काममाकूतिं वाचः सत्तमसीमहि पशूनामरूपमन्नस्य मयि श्रीः श्रेयतां यशः कर्दमेन प्रजा भूतां वै सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिगले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै शेर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपः वै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य तां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत विल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु वां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुतु मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपः वै श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनामरूपमन्नस्य मयि श्रीः श्रेयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिगले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ इदं महालक्ष्मै नमः ॐ
हिरण्यवर्णां हरिणीं सुवर्णजितस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वम्बुरसानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वहवै शेर्मार्देवी अजुस्तां कांसोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपहवै श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत विल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं मनसः काममाकूतिं वाचः सत्तमसेमहे पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकले तव समे गृहे निच देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मी मनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वम्बुरसानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै शेर्मार्देवी अजुस्तां कांसोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पदमे स्थितां पद्मवर्णा तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तो वृक्षोत विल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं मनसः काममाकूतिं वाचः सत्तमसीमहि पशूनामरूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूतां वै सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले
आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै शेर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य तां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोदविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु वां देवसखः कीर्तिश्च वडिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे चुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियां मनसः काममाकूतिं वाचः सत्यमसीमहि पशो नाम रूपमन्नस्य मयि श्रीः सयदां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिगली तव समे ग्रहे निजदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ इदं महालक्ष्मै नमः ॐ हिरण्यवर्णां हरिणीं सुवर्णजदस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वहवै शेर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तरपयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोतविल्वः तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं
मनसः काममाकूतिं वाचः सत्तमसेमहे पशूनामरूपमन्नस्य मयि श्रीः श्रेयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकले तव समे गृहे निच देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मी मनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पद्मे स्थितां पद्मवर्णा तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत विल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरुणुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं मनसः काममाकूतिं वाचः सत्तमसीमहि पशूनामरूपमन्नस्य मयि श्रीः श्रेयतां यशः कर्दमेन प्रजा भूतां मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकले तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनवगामनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मार्देवी अजुस्तां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तान्तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां मृडे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोत विल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु वां देवसखः कीर्तिश्च मणिनासः
प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे चुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपः वै श्रियां मनसः काममाकूतिं वाचः सत्यमसीमहि पशो नाम रूपमन्नस्य मयि श्रीः संयदाम्यसः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिगले तव समे ग्रहे निज देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं प्रभूतं गावो दास्युस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकामः सततं जपेत् ॐ इदं महालक्ष्मै नमः इति श्रीसूक्तम्।